तत्र एतत् प्रवर्तते, तत्र गच्छामः। एकक्षणं, कुत्र अस्ति तद्? इदानीं तत्र योजयामि। तत्र सत्राणकथा प्रोग्राम् प्रवर्तते, तत्र योजयामि भवतः अपि। अस्तु महोदय। सर्वेभ्यः अभिनन्दनानि। अधुना अहं गोविन्दमहोदयं निवेदयामि। नमस्ते गोविन्दमहोदय, कृपया बोधयतु, वदतु। क्षम्यताम्। श्रूयते वा मम ध्वनिः? आं महोदय, श्रूयते। अस्तु, सम्यक्। तत्र प्रथमं तु अत्र अधुना ये सन्ति तेभ्यः सर्वेभ्यः अद्य वैशाख पूर्णिमा, तन्निमित्तं शुभाशयाः। भवन्तः सर्वे सत्यनारायणकथा चलच्चित्रं दृष्टवन्तः सन्ति। सः देवः अस्मान् सर्वान् पातु इति सम्प्रार्थ्य द्वित्राणि वचनानि। तत्र एकं तु यथा वयं जानीमः, संस्कृतभारती संस्कृतेन एव संस्कृतस्य प्रचारं कर्तुम् इच्छति। तन्निमित्तमेव तत्र सम्भाषणशिबिराणि इति संस्कृतमाध्यमेन एव संस्कृतशिबिराणि वयम् आयोजयामः। भारते, अमेरिकादेशे, अन्यत्र सर्वत्र। अनन्तरं न केवलं संस्कृतं एवं सम्भाषण द्वारा तत्र तस्य प्रचारः, परन्तु अन्यमाध्यमानि यानि सन्ति तद्वारापि संस्कृतस्य प्रचारः भवतु इति अस्माकं चिन्तनम्। अन्यानि माध्यमानि नाम एवं चलच्चित्राणि इति। तत्र भारते अधुना लघु चलच्चित्रोत्सवः सामान्यतया प्रतिवर्षं ते आयोजयन्ति। संस्कृतभारती अमेरिका तः अपि तत्र सहयोगः भवति। वयं एवं चिन्तितवन्तः अत्र अमेरिकादेशे अपि चलच्चित्रमाध्यमं स्वीकृत्य तद्वारा संस्कृतस्य प्रचारं कुर्मः इति। तत्र प्रश्नः आगतः, आदौ किं कुर्मः इति। तदा अस्माकं प्रचारगणस्य कार्यकर्तारः, हर्ष टक्कर् महोदयः अत्र अस्ति, अनन्तरम् अन्ये कार्यकर्तारः चिन्तितवन्तः यत् सत्यनारायणकथा तु सर्वे सामान्यतया वर्षे एकवारं वा तां कथां शृण्वन्ति। सत्यं, केचन जनाः तु व्रतरूपेण प्रतिमासं पूजामपि कुर्वन्ति, कथामपि शृण्वन्ति। अन्ये तु कदाचित् अन्यत्र मन्दिरे वा अथवा बन्धुजनस्य गृहे अथवा अन्यत्र वा गत्वा भवन्ति, तत्र कथां शृण्वन्ति इति। तर्हि प्रश्नः आगतः, एषा तां कथां तु जनाः अन्यया भाषया, विशेषतया अमेरिकादेशे तु, अमेरिका केनडा देशयोः तु आङ्ग्लभाषया तां कथां वयं पठामः पूजानन्तरं। तत्र प्रश्नः आगतः, एतामेव कथां वयं सरलसंस्कृतेन रचयामः, तेन एतत् माध्यमेन जनाः सत्यनारायणकथां श्रोतुं शक्नुयुः इति। सो तदनुगुणं कार्यम् आरब्धम्। अनन्तरं
अन्ततो गत्वा अनेकेषां साहाय्येन सहयोगेन योगदानेन च अधुना एतत् सम्पूर्णतया निर्मितं। एतस्य चलच्चित्रस्य लोकार्पणकार्यक्रमः गतमासे चैत्रपूर्णिमायां पदभवने अभवत्। तत्र अनेके जनाः आगतवन्तः। एतस्य चलच्चित्रस्य एतन्निमित्तं मुख्यतया अरुण् महेश्वरी इति एकः अस्माकं तत्र हितैषी जनः प्रारडतः। सः अनन्तरम् अनेके अपि तत्र गोफण्ड्मी इति यद् भवति तद्वारा अपि एतन्निमित्तं धनसाहाय्यं कृतवन्तः सन्ति। सो अरुण् महेश्वरी महोदय लोकार्पणकार्यक्रमे आसीत्। अनन्तरं अन्ये जनाः अपि अत्र भागं वहन्तु इति कृत्वा एवम् आन्लैन् माध्यमेन अपि अद्य लोकार्पणकार्यक्रमः अभवत्। इतः परम् एतस्य चलच्चित्रस्य प्रदर्शनम् अन्यत्रापि वयं कर्तुम् इच्छामः। ये एवं एतादृश इन् पर्सन् स्क्रीनिङ्ग् कर्तुम् इच्छन्ति अस्माकं तत्र जालपुटे अहं चिन्तयामि प्रायः SSNK@ तत्र ईमेल् ID अस्ति। तत्र चाट् मध्ये प्रायः हर्ष महोदय योजयति। अनन्तरं अस्माकं वाट्साप् इत्यादिषु माध्यमेषु एतादृश प्रैवेट् स्क्रीनिङ्ग् निमित्तं किं करणीयं तदपि वयं सूचयामः। यथा आरम्भे उक्तवान् भवन्तः सर्वे आगतवन्तः अनन्तरं दृष्टवन्तः सन्ति। एतस्मिन् विषये कृपया अन्यानपि सूचयन्तु। एवं संस्कृतभारत्या एतत् कृतमस्ति इति आसक्ताः जनाः यथा अहं सूचितवान् अस्मि अस्माकं जालपुटे एतस्य विषये विवरणानि सन्ति। अनन्तरं तत्र एतन्निमित्तमेव चिन्तयामि प्रायः तत्र ssnk.sbusa.org तथा अस्ति। तत्र गत्वा विवरणानि प्राप्तुं शक्नुमः। पुनः सत्यनारायणस्वामी अस्मान् सर्वान् पातु इति सम्प्रार्थ्य विरमामि। इति शं नमो नमः। नमो नमः। धन्यवादः महोदय। श्री सत्यनारायणाय नमः। जयतु संस्कृतम्। शान्तिमन्त्रेण विरमामः, किन्तु 9:30 कथामाला प्रतिदिनं कथामाला कार्यक्रमः प्रचलति। तर्हि सर्वे अत्र एव स्थित्वा तत् अपि श्रोतुं शक्नुवन्ति 9:30 5 निमेष। नमस्ते, हरि ओम्। नमस्ते हरि महोदय। ओम् महोदय। हरि ओम्। महोदय, दट् SSNS something पुनः एकवारं वदतु महोदय। सूचयामि। सो तत्र सङ्केतः भवति SSNK। अत्र जूम् चाट् मध्ये योजयामि। एवमस्ति। तत्र गच्छन्ति चेत् तत्र विवरणानि भवन्ति तस्य कथं किम् अस्ति इत्यादिकम्। अनन्तरं ततः एव भवन्तः एतद् प्राप्तुं शक्नुवन्ति विवरणानि एव। सो एवं भवति। तत्र अस्माकं संस्कृतभारत्याः जालपुटसङ्केतः अस्ति किल, तत्रैव SSNK इति लीड् तत्र डोमेन् टेक्स्ट् भवति। SSNK एवम् अस्ति किल, तत्र प्रायः द्रष्टुं शक्नुमः तथा। अस्तु, तर्हि वयम् एतदेव तत्र ट्रेलर् अपि अस्ति इत्यादिकम्। एतद् लोकार्पणकार्यक्रमः भवति किल, तस्मिन् विषये अत्र अस्ति, तावदेव। अस्तु, वयम् आरम्भं कुर्मः। तत्र अहमेव प्रथमं श्लोकं वदामि। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्।
तो तर्हि गतसप्ताहस्य रेकार्डिङ्ग् अहम् आरोपितवान्, परन्तु गणेन प्रेषितवान्, विस्मृतवान् लिङ्क् प्रेषयितुं। प्रेषयामि, गतसप्ताहस्य अपि प्रेषयामि, अनन्तरम् अस्मिन् दिने अथवा वर्गे यत् रेकार्डिङ्ग् भवति तदपि प्रेषयामि। तर्हि भवन्तः अभ्यासं कर्तुं शक्तवन्तः गतसप्ताहे? आम्, सम्यक्। तत्र अहम् उक्तवान् आसम्, तत्र कोऽपि किं वदामि, अभ्यासः तत्र स्थितान् अभ्यासान् समापयन्तु इति प्रायः कृतवन्तः स्युः। तत्र स्मरन्ति वा किमिति? तत्र तु अभ्याससङ्ख्या 25तः आरभ्य 25, अनन्तरं 26, 27, 28, 29 अपि किल, 30 तत्। आम्, इत्युक्ते षष्ठस्य पाठस्य अभ्यासाः इति कुर्वन्तु चेदेव तत्र परीक्षायां भवन्तः सम्यक् लेखितुं शक्नुवन्ति। अस्तु, तर्हि वयम् अग्रे सरामः। तत्र एतावत्पर्यन्तं यत् पठितवन्तः प्रथम पाठतः षष्ठपाठपर्यन्तं, तत्र कोऽपि प्रश्नः अस्ति वा कस्यापि? नास्ति। अस्तु, तर्हि सप्तमं पाठं पठामः। सप्तमे पाठे किमस्ति? मल्लिकार्जुन महोदय वक्तुं शक्नोति वा? भवान्, राकेशः, भवान् वक्तुं शक्नोति? आम्, वक्तुं शक्नोति महोदय। अस्तु, तर्हि अभ्यासदर्शिनी पुस्तके सप्तमः पाठः, शीर्षकं किं, टैटल् किम् अस्ति, पठतु। आम्, भूतकाले एकवचन बहुवचन। सो एकवचनान्तरूपाणि बहुवचनरूपाणि भूतकाले इति भवति। तत्र भूतकालः इत्युक्ते तत्र वयं जानीमः वर्तमानकालः इत्युक्ते क्रियापदानां विषये वर्तमानकालः। उदाहरणं गच्छति, पठति, लिखति अथवा पठामि, वदामि, लिखामि, एतानि सर्वाणि रूपाणि वर्तमानकाले सन्ति। क्रियापदानि क्रियापदस्य अथवा क्रियापदानां वर्तमानकालरूपाणि सन्ति। तर्हि भूतकाले रूपाणि कथं भवन्ति? क्रियापदानामेव रूपाणि सन्ति, यथा गच्छति, पठति, लिखति इत्यादीनि रूपाणि सन्ति वर्तमानकाले, तथा भूतकाले अपि रूपाणि भवन्ति एव। परन्तु अत्र तु किमस्ति, वयं किञ्चित् भिन्नप्रकारेण अत्र पठामः। भिन्नप्रकारः इत्युक्ते किं? तत्र पठितवान् अथवा पठितवती इति तत्र पुल्लिङ्गे स्त्रीलिङ्गे भूतकालरूपद्वयं। तत्र क्रियापदम् इत्युक्ते किं? क्रियापदेषु लिङ्गभेदः न भवति। लिङ्गभेदः न भवति इत्युक्ते किं? बालकः पठति, बालकः इति पुल्लिङ्गे, पठति इति क्रियापदं। बालिका पठति, बालिका इति स्त्रीलिङ्गे अस्ति, पुनः पठति एव तत्र। इत्युक्ते क्रियापदानां संस्कृतभाषायां तत्र लिङ्गभेदः न भवति। पुरुषभेदः भवति। पुरुषभेदः इत्युक्ते यथा राकेशः पठति, अहं पठामि, तत्र पुरुषभेदः इति वदामः। तन्नाम राकेशः पठति, अन्यः कश्चित् तत्र पठति इति क्रियापदम्। अहम् इति भवति, तत्र अहं पठामि इति तत्र रूपं भवति। प्रथमपुरुषः उत्तमपुरुषः इति तत्र पुरुषभेदः भवति।
तथैव वचनभेदः भवति। वचनभेदः इत्युक्ते एकवचने पठति पठन्ति, बालकः पठति बालकाः पठन्ति, अथवा अहं पठामि वयं पठामः। इत्युक्ते क्रियापदम् इत्युक्ते पुरुषभेदः भवति, वचनभेदः भवति, परन्तु लिङ्गभेदः नास्ति। परन्तु अत्र किमस्ति? पठितवान् पठितवती इति अस्ति, लिङ्गभेदः अस्ति। तर्हि क्रियापदं वा? न, क्रियापदं नास्ति, परन्तु क्रियापदस्य अर्थं ददाति। अवगतम्? सो तर्हि पठति गच्छति पठामि गच्छामि क्रियापदं, पठितवान् गतवान् पठितवती गतवती क्रियापदं नास्ति, क्रियापदस्य अर्थं ददाति, क्रियापदं नास्ति। अवगतम्? सो क्रियापदं नास्ति इत्युक्ते किं? नामपदं। तत्र संस्कृतभाषायां आङ्ग्लभाषया तु पदम् इत्युक्ते अनेकानि सन्ति। इत्युक्ते पदानां तत्र विविधानि पदानि भवन्ति। विविधानि पदानि नाम तत्र उदाहरणं नौन् इति वदन्ति, प्रोनौन् इति वदन्ति, वर्ब् इति वदन्ति, अड्वर्ब् इति वदन्ति, अड्जेक्टिव् इति वदन्ति, कञ्जङ्क्षन् इति वदन्ति। एवं तत्र 8 विधानि पदानि भवन्ति इति आङ्ग्लभाषायाः व्याकरणानुसारं भवन्ति। परन्तु संस्कृत व्याकरणानुसारं केवलं पदद्वयमेव, एकरीत्या सुलभं। तत्र 8 विधानि पदानि, संस्कृतभाषायां तु पदद्वयमेव। पदम् इत्युक्ते तत्र तन्निमित्तमपि संस्कृतव्याकरणे यथा आङ्ग्लभाषा अपि भवति, अत्रापि किञ्चन विश्लेषणात्मकं विवरणं भवति पदम् इत्युक्ते किम् इति। सो तदनुगुणं क्रियापदम् अथवा क्रियापदं नास्ति नामपदम् इति तत्र। सो नामपदमिति जनरिक् टर्म् इति चिन्तयामः तावदेव। सो क्रियापदम् इत्युक्ते तत्र गच्छति पठति गच्छामि पठामि तथा, अथवा गमिष्यति पठिष्यति इत्यादीनि। इदानीम् अस्माकं क्रियापदकोष्ठकमस्ति किल, तत् स्वीकुर्मः, 12 पेज् हैण्डौट्। सो तत्र पठति तद् रोपयिष्यामः। सो प्रथमकालमध्ये किमस्ति? पठति इति अस्ति, तद् क्रियापदम्। किमर्थम् इत्युक्ते इदानीमेव उक्तवान् तद् क्रियापदम् इति। अनन्तरं द्वितीयकालमध्ये पठतु इति अस्ति, तत्रापि क्रियापदं। किमर्थं? बालकः पठतु बालिका पठतु, रूपं समानं तत्र, इत्युक्ते लिङ्गभेदः नास्ति तत्र। अनन्तरं तृतीयकालं पठितवान् पठितवती, तत्र तु लिङ्गभेदः अस्ति, इत्युक्ते तृतीयकालमध्ये यदस्ति तद् क्रियापदं नास्ति, क्रियापदस्य अर्थं ददाति, क्रियापदं नास्ति। अनन्तरं चतुर्थे स्तम्भे यदस्ति तत्र पठिष्यति इति अस्ति, एकमेव रूपम्, इत्युक्ते लिङ्गभेदः नास्ति। बालकः पठिष्यति बालिका पठिष्यति। सो तर्हि लिङ्गभेदः नास्ति इति कृत्वा पठिष्यति इत्यपि क्रियापदं तत्। सो प्रथमकालमध्ये क्रियापदं, द्वितीयकालमध्ये पठतु क्रियापदं, चतुर्थकालमध्ये यदस्ति पठिष्यति क्रियापदं, पठितवान् पठितवती तृतीयकालमध्ये क्रियापदं नास्ति। अनन्तरं तत्र पठित्वा इति भवति, सो तदपि क्रियापदं नास्ति, क्रियापदस्य अर्थं ददाति, क्रियापदं नास्ति। तद् वयं नामपदम् इत्येव चिन्तयामः। परन्तु तत्र प्रश्नः आगच्छति, परन्तु एकमेव रूपमस्ति किल पठित्वा इति, किमर्थं रूपद्वयं नास्ति, लिङ्गभेदः नास्ति, नामपदं कथं भवति इति। सो नामपदानामेव तत्र सब्सेट् इति वदामः, तानि सन्ति यत्र लिङ्गभेदः न भवति। कानिचन नामपदानि यत्र लिङ्गभेदः न भवति, क्रियापदमपि क्रियापदं नास्ति, नामपदमस्ति,
परन्तु लिङ्गभेदः नास्ति तर्हि तानि नामपदानि तेषां कृते इतोपि एकं विशेषं तत्र पदं भवति तेषां विवरणार्थम्। अव्ययम् अव्ययम् इति वदामः। किं वदामः? अव्ययम् इति। अव्ययम् इत्युक्ते नामपदं, परन्तु तत्र एकमेव रूपं भवति त्रिषु लिङ्गेषु अपि। न केवलं त्रिषु लिङ्गेषु एकमेव रूपं, तत्र सप्तसु विभक्तिषु अपि एकमेव रूपं, त्रिषु वचनेषु अपि एकमेव रूपम्। इत्युक्ते एकमेव रूपं सर्वत्र भवति तत् तावदेव। इत्युक्ते उदाहरणं तत्र पठित्वा इति अस्ति। बालकः पठति, खादति अथवा क्रीडति। प्रथमं पठति सः, अनन्तरं क्रीडति। वयं तदेव इच्छामः किल, अस्माकं बालाः शालातः आगच्छन्तु, प्रथमं पठन्तु, अनन्तरमेव ते क्रीडन्तु इति वयं चिन्तयामः। अस्तु, तथा बालकः पठति, बालकः क्रीडति। यदि वयं वाक्यद्वयमपि योजयितुम् इच्छामः, एकः उपायः इत्युक्ते पठित्वा इति। तत् बालकः पठित्वा क्रीडतु अथवा क्रीडति तथा। तर्हि वयं वदामः बालकः अस्ति, भवान् पठित्वा क्रीडतु। पूर्वं मा क्रीडतु, पठतु अनन्तरं क्रीडतु। इत्युक्ते भवान्, बालकं वदामः, भवान् पठित्वा क्रीडतु। बालिका अस्ति, किं वदामः? बालिका, हे बालिके भवती पठित्वा क्रीडतु। तत्रापि पठित्वा एव, इत्युक्ते लिङ्गभेदः नास्ति तत्र। तर्हि इदानीम् अस्माकं गृहे एकः एव बालकः नास्ति, द्वित्राः सन्ति इति चिन्तयामः। तत्र किं वदन्ति भारते, लक्ष्म्याः 8 रूपाणि, सन्तानलक्ष्मीः इति अपि देवी अस्ति। तस्याः अनुग्रहेण द्वित्राः बालाः सञ्जाताः इति चिन्तयामः, अधिकाः बालाः। तेन किं वदामः वयं? हे बालाः, भवन्तः, सामान्यतया किं भवति, सर्वाः बालिकाः भवन्ति, तत्र स्त्रीलिङ्गे वाक्यप्रयोगः बहुवचने। एकः वा बालकः भवति तर्हि पुल्लिङ्गे वाक्यप्रयोगः भवति। किं वा कुर्मः, तथा अस्ति। तर्हि किं वदामः? हे बालाः, भवन्तः पठित्वा क्रीडन्तु। क्रीडन्तु इति बहुवचने भवति, परन्तु पठित्वा इति एकमेव रूपम्। एकवचने अपि पठित्वा, बहुवचने अपि पठित्वा। अस्तु वा? अथवा तत्र विभक्तिरूपमपि, उदाहरणं तत्र किं वदामः? पठित्वा, बालकः पठित्वा क्रीडति। बालक किं वदामः? बालकः पठित्वा क्रीडति, तत्र विभक्तिरूपं कथं परिवर्तनं कुर्मः इति चिन्तयन् अस्मि। किमर्थमित्युक्ते अत्र पठित्वा इति अस्ति किल, तत्र किञ्चित् डिफ्रेण्ट् एनिमल् अस्ति तद् पदं। तत्र किमस्ति इत्युक्ते उदाहरणं पठति क्रीडति, तत् यः पठति सः क्रीडति, तदा एव पठित्वा इति भवितुमर्हति। उदाहरणं राकेशः पठति, गोविन्दः क्रीडति, तत्र पठित्वा इति न भवति। किमर्थमित्युक्ते जनः भिन्नः तत्र। अस्तु, एवं कुर्मः। अहं पठित्वा क्रीडामि। एवं कुर्मः। तत्र तत्रैव तत्र किञ्चित् कष्टं, तत्र विभक्तिरूपं तत्र परिवर्तनं किञ्चित् तावत् तथा न भवति, अन्यत्र चिन्तयामः। अस्तु, तर्हि किं वक्तुम् इष्टवान् इत्युक्ते, क्रियापदानां लिङ्गभेदः न भवति, नामपदानां लिङ्गभेदः भवति। येषां नामपदानां लिङ्गभेदः नास्ति, तानि नामपदानि अव्ययानि इति वदामः।
तावदेव। अव्ययानि इत्युक्ते त्रिषु लिङ्गेषु सप्तसु विभक्तिषु त्रिषु वचनेषु तेषां रूपं समानम्। अस्तु। तथैव तुमुन् इति तत्र पठितुम् इति अस्ति, तदपि तथैव। इत्युक्ते अस्माकं क्रियापदकोष्टकं यदस्ति पेज् 5 and 6 तत्र त्रीणि क्रियापदानि सन्ति, त्रीणि क्रियापदानि न सन्ति। पूर्वं न ज्ञातवन्तः, इदानीं वयं जानीमः। अत्र अस्मिन् पाठे भूतकालस्य रूपाणि पठितवान्, गतवान्, लिखितवान्, तानि क्रियापदानि वयम् अत्र तेषां विषये पठामः इति अस्ति, एकवचने बहुवचने तत्र। अस्तु वा? सो तर्हि अन्यत् किं भवति इत्युक्ते यथा क्रियापदानां लिङ्गभेदः नास्ति, पुरुषः इति वदामः, अत्र नामपदानां विषये तत्र विभक्तिरूपाणि भवन्ति, लिङ्गभेदः भवति तत्र, परन्तु पुरुषभेदः नास्ति तत्र। तन्नाम मीन् उदाहरणं पठितवान् इति तत्र क्रियापदस्य अर्थं ददाति। तत्र बालकः पठितवान्, प्रथमपुरुषे बालकः इति तत्र, परन्तु पठितवान् इति रूपम्। अहम् उत्तमपुरुषे तत्र किं वदामः, रूपं भवति, परन्तु अहम् अपि पठितवान् इत्येव। सो बालकः पठितवान्, अहं पठितवान्, तत्र भवति। बालिका पठितवती, विद्या भगिनी वदति अहं पठितवती इति तत्र तथा। तत्र केवलं लिङ्गभेदः भवति, परन्तु पुरुषभेदः न भवति। अस्तु, वयम् अग्रे सरामः। विशेषः कः इति जानीमः। कृष्णार्जुन, भवान् पठति वा? प्रथमा रो पठति, पठितवान्। अत्र पुस्तके पेज् नंबर 42। पठति, पठन्ति, पठितवान्, पठितवन्तः, पठितवती, पठितवत्यः। भवान् पठितवान्, तत्र तु पठन्ति इति उक्तवान्। पठितवान्, अहं बहुवचनमपि उक्तवान् महोदय। ओ अस्तु अस्तु। पठति, पठन्ति, पठितवान्, पठितवन्तः, पठितवती, पठितवत्यः। सम्यक् सम्यक् सम्यक्। यथा वयं पूर्वम् अहम् उक्तवान् आसम्। सम्यक् सम्यक्, उत्तमं। स्मरति स्मरति, इत्युक्ते भवतः कम्प्यूटर् कार्यं करोति। उत्तमम्। अस्तु, भवतः NI नेचुरल् इण्टेलिजेन्स् कार्यं करोति। अस्तु, विद्या भगिनी द्वितीय रो गच्छति। क्रीडति, क्रीडतु, गच्छति। न भगिनी भगिनी, तत्र पुस्तके क्रियापदकोष्टकं न, पुस्तके पेज् 42। पेज् 42 गच्छति। गच्छति, गतवान्, गतवन्तः, गतवती, गतवत्यः। गच्छति गच्छन्ति बहुवचनरूपमपि। गच्छति गच्छन्ति। अनन्तरं तत्र एकः सामान्य अंशः तत्र पठितवती, गतवती, ई अस्ति तत्र, ईकारान्तः शब्दः अथवा कदाचित् वयं यदा लिखामः गतवती इति ह्रस्व इकारः भवति, दोषः। मेक् शूर् दट् यु दीर्घः ईकारः भवति। यदा भवन्तः लिखन्ति परीक्षायां ह्रस्व इकारं लिखन्ति, अङ्कः गतः। राधा भगिनी वदति। आं महोदय। वदति, वदन्ति, उक्तवान्, उक्तवन्तः, उक्तवती, उक्तवत्यः। अत्र किञ्चित् भेदः। उक्तवान् इति तत्र वदति इति अस्ति किल, तत्र उक्त उ इति भवति तत्र। राकेश लिखति। लिखति, लिखन्ति, लिखितवान्, लिखितवन्तः, लिखितवती, लिखितवत्यः। अस्तु, मल्लिकार्जुन करोति। करोति, कृतवान्, कुर्वन्ति, करोति, कुर्वन्ति, सः कृतवान्, ते कृतवन्तः, सा कृतवती, ताः कृतवत्यः।
सम्यक् उत्तमं मल्लिकार्जुन महोदयः तदपि योजितवान् सम्यक् कृष्णार्जुन अन्तिम पश्यति म्यूट् मध्ये अस्ति कृष्णार्जुन क्षम्यतां पश्यति पश्यन्ति दृष्टवान् दृष्टवन्तः दृष्टवती दृष्टवत्यः सम्यक् तर्हि विद्या भगिनी अनन्तरं यद् अस्ति भूतकाले अपठत् पठतु भूतकाले अपठत् आगच्छत् अगच्छत् अगच्छत् अवदत् इत्यादीनि रूपाणि अपि प्रयुज्यन्ते किन्तु तानि रूपाणि उपयोक्तव्यानि चेत् उपसर्ग सहित धातूनां प्रयोगे जागरूकता आश्रयणीय भवति तदैव दोषाणां संभावना अत्यधिका अतः सरलता दृष्ट्या गतवान् पठितवान् इत्यादीनि रूपाणि प्रयुज्यन्ते सरलता दृष्ट्या एकमेव पदम् तर्हि अत्र यद् लिखितमस्ति तस्य अवगमनं कथं सो पेज् 5 स्वीकुर्मः पेज् 5 स्वीकुर्वन्तु स्वीकृत्य एकैकं किं वदामः तत्र पठति तत्र किं करणीयमस्ति पठति अस्ति किल अन्तिमम् अक्षरं किम् अन्तिमम् अक्षरं किम् इकारः न तु ति इत्युक्ते तत्र अक्षरद्वयम् अभवत् अहं केवलम् अन्तिमम् अक्षरं पृष्टवान् अन्तिमम् अक्षरम् इ ति इति वदन्ति चेत् अन्तिम अक्षरद्वयम् अभवत् If I ask you for the last one, you should give me the last one, not last two. Okay. अस्तु इकारः संस्कृत एतद् तत्र स्पष्टता अस्ति अक्षरं नाम प्रत्यक्षरं तत्र अक्षरं तत्र अस्तु वा अन्तिमम् अक्षरम् इ अस्ति तत्र किं करणीयमस्ति भूतकालस्य क्रियापदार्थं तत्र बहु सुलभम् इ अस्ति किल पैकिंग प्रेषयन्तु स्वगृहं तत्र यदि प्रेषयामः किं भवति पठति इ गतं किम् अस्ति इदानीं पठत् इति अस्ति अनन्तरम् इ गतम् इ स्थाने अ आनयन्तु आरम्भे योजयन्तु तावदेव किं भवति अपठत् अपठत् इति भवति आपठत् न तद् भिन्नं तथा न वदामः ह्रस्व अकारः अपठत् अस्तु वा राकेश भवान् वदतु अपठत् अपठत् तथा वक्तव्यं किमर्थं राकेशम् उक्तवान् इत्युक्ते राकेशः तु अत्र कृष्णार्जुन भवान् तु आन्ध्रदेशीय किल आं महोदय अस्तु मल्लिकार्जुनजी भवान् अहमपि आन्ध्रदेशे विद्या भगिनी भवती तमिळ्तः किल तमिळ्नाडुतः अथवा कर्णाटकतः भवति अस्तु तर्हि वयं सर्वे दक्षिणभारतीयाः राकेशः किञ्चित् उत्तरभारतीयः सः तु प्रायः गुजराती जनः वा भवान् गुजराती सत्यं सो उत्तरभारतीयाः तद् किं वदामः ह्रस्व अकारं सम्यक् वदन्ति सो तदर्थमेव अपठत् उत्तमम् अस्तु तेषाम् अन्यत्र भवति उदाहरणं सः उक्तवान् किल तत्र गतवान् गतवती तत्र तु गतवान् इति उक्तवान् सः तत्र तेषां दोषः भवति इत्युक्ते संस्कृतम् अस्माकं सर्वेषां कृते अत्र अमेरिकादेशे प्रौढशाला छात्राणां कृते संस्कृतभारत्या संस्कृतम् एस् ए फॉरेन लैंग्वेज इति शिक्षणक्रमः अस्ति न केवलं तेषां कृते अस्माकं सर्वेषां कृते संस्कृतं फॉरेन लैंग्वेज अस्ति तदर्थमेव वयम् एवं दोषं कुर्मः अस्तु तर्हि एवं कुर्मः
तत्र क्रियापदकोष्टकं स्वीकृत्य वर्तमानकाले किं रूपं भविष्यत् क्षम्यतां भूतकाले किं रूपं भवति पठति अपठत् हा कृष्णार्जुन क्रीडति अक्रीडत् अक्रीडत् हा विद्या भगिनी भवति भवति अभवत् अभवत् अस्ति आसीत् इति भवति तद् अहम् उक्तवान् राधा भगिनी अनन्तरम् अस्ति अनन्तरं सा गतवती राकेश लिखति अलिखत् मल्लिकार्जुन खादति अखादत् सम्यक् कृष्णार्जुन मिलति अमिलत् विद्या भगिनी हसति अहसत् राकेश निन्दति अनिन्दत् अस्तु मल्लिकार्जुन धावति अधावत् अस्तु कृष्णार्जुन पतति अपतत् विद्या भगिनी नयति अनयत् अनयत् हा राकेश आनयति इदानीं तत्र इदानीं वयं किं कुर्मः तत्र गर्तमिति वदन्ति गर्ते पतामः तत्र तत्र कदाचित् भारते तत्र भारते न अत्रापि भवति विशेषतया न्यूयार्क् नगरे बहूनि भवन्ति तत्र पतामः तत्र वयं यत्र उपसर्गः भवति तत्र एवं तावत् सुलभं न भवति तत्र किं करणीयं भवति उपसर्गः अस्ति किल प्रथमं तु उपसर्गः ततः ततः निष्कासनीयः इत्युक्ते पार्थक्येन स्थापनीयः अनन्तरं पुनः योजनीयः कथम् आनयति इति अस्ति उपसर्गः आ इति अस्ति तद् कोशे स्थापयामः पाकेट् तत्र स्थापयामः इदानीं तु नयति इति क्रियापदं नयति इति क्रियापदं विद्या भगिनी तत्र रूपं किं नयति नयत् आनयत् अनयत् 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 इति रूपम् इदानीं किं कुर्मः अनयत् सो नयति अनयत् इदानीम् आ इतः आनयामः अस्माकं कोशे अस्ति किल ततः आ इति आनयामः अनयत् अस्ति आ प्लस् आ एव तत् आनयत् इति भवति अवगतम् आनयत् किं करणीयमस्ति उपसर्गः निष्कासनीयः रूपं किम् इति ज्ञातव्यम् अनन्तरम् उपसर्गः पुनः योजनीयः तत्र कदाचित् सन्धिः भवति सन्धियुक्तं तत् पदं वक्तव्यं क्रियापदम् अस्तु वा आनयत् इति राधा भगिनी आनयति अनन्तरं किम् अस्ति क्रियापदकोष्ठके पेज् 5 or 6 प्राप्तवती वा आम् वदति वदति अवदत् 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 मल्लिकार्जुन स्मरति अस्मरत् अस्मरत् कृष्णार्जुन गच्छति अगच्छत् विद्या भगिनी अनन्तरं किम् अस्ति आगच्छति आगच्छत् आगच्छत् इति भवति आगच्छत् राकेश इच्छति अत्रापि किञ्चित् कष्टं भवति ऐच्छत् इति भवति प्लस् ऐच्छत् तत्र राधा भगिनी आं महोदय उत्तिष्ठति औत्तिष्ठत् न उत् इति अस्ति तद् निष्कासनीयं प्रथमम् उत् इति उपसर्गः तिष्ठति इति अस्ति तत्र किं भवति तिष्ठति अतिष्ठत् अतिष्ठत् इति अस्ति उत् इति आनेतव्यम् उत् अन्तिमम् अक्षरं किं तकारः यदा कदापि अहं पृच्छामि
अन्तिमम् अक्षरं किं तदा भवन्तः किं वदन्ति इकारान्त यत्किमपि अक्षरमस्ति तत्र कारः इति योजयन्तु तकारः गकारः पकारः अकारः ऐकारः औकारः तथा वदन्तु अवगतम् अवगतम् सुलभं भवति तत्र नो चेत् व्यञ्जनानां उच्चारणे कष्टम् अनुभवामः केवलं व्यञ्जनं वक्तुं परन्तु ता इति वक्तुं न शक्नुमः किमर्थं ता इत्युक्ते तकारः अपि अस्ति अकारः अपि अस्ति तद् न भवति तदर्थमेव संस्कृतव्याकरणे किं वदन्ति कारः ओङ्कारः तत् श्रुतवन्तः किल भवन्तः कारः इति योजयामः अस्तु वा अस्तु तर्हि उत् तत्र तकारः अस्ति अतिष्ठत् प्रथमम् अक्षरं किम् अकार अकारः तो तकारः अकारः यदा तत्र मेलनं भवति तयोः तेन तकारस्य स्थाने दकारः भवति गोविन्द दकारः भवति उत् उद उद् उदतिष्ठत् इति भवति किं भवति उदतिष्ठत् वदन्तु उदतिष्ठत् इति अवगतम् मल्लिकार्जुन उत्तिष्ठति अनन्तरं महोदय महोदय एतत् पुनरेकवारं वदतु महोदय तदेव तत्र उत्तिष्ठति इति क्रियापदं तत्र उपसर्गः उत् इति उपसर्गः सः उपसर्गः ततः निष्कासनीयः तत्र तिष्ठति इति क्रियापदं तिष्ठति इति वर्तमानकाले भूतकाले अतिष्ठत् इति भवति अनन्तरम् उपसर्गः आनेतव्यः पुनः योजनीयः तत्र उत् प्लस् अतिष्ठत् तत्र उत् इति अस्ति तत्र तकारस्य स्थाने तकारः भवति सन्धिः उद् प्लस् उदतिष्ठत् इति भवति अवगतम् उत् प्लस् आ प्लस् तिष्ठति किं उत् प्लस् आ प्लस् तिष्ठति वा तिष्ठति न वदति तिष्ठति न तिष्ठत् भूतकालस्य रूपं किल इदानीं सो उत् प्लस् आ प्लस् तिष्ठत् नो भगिनी उत्तिष्ठति इति अस्ति तत् उपसर्गः कः उत् तद् भवति इदानीं ततः निष्कासयतु अवशिष्टं किं तिष्ठति तिष्ठति इति क्रियापदं तस्य पठति अपठत् तिष्ठति अतिष्ठत् मल्लिकार्जुन भवान् मा वदतु राधा भगिनी अतिष्ठत् अतिष्ठत् इति अस्ति ता नास्ति ती नास्ति अतिष्ठत् अस्तु इदानीं तत्र उपसर्गं योजयतु उत् इति किं भवति उत् प्लस् अतिष्ठत् तत्र उत् अस्ति किल तकारस्य स्थाने दकारः भवति सन्धि तत् जानीमि वदतु इदानीम् उदतिष्ठत् भवति उदतिष्ठत् अवगच्छति वा अवगच्छामि महोदय पिबति अपिबत् कृष्णार्जुन त्यजति अत्यजत् अत्यजत् विद्या भगिनी विद्या भगिनी श्रूयते वा पश्यतु पश्यति किल अपश्यत् राकेश उपविशतु उपविशति अविशत् उपविशत् न उपविशति इति अस्ति उप निष्कासयतु विशति भवति विशति किं भवति विशति अविशत् अविशत् उप इति आनयतु उप अविशत् उपाविशत्
सन्धिः मीन् यु केनाट् केम् देर् उपाविशतु एकमेव उप उप तत्र अन्तिमम् अक्षरम् आ अविशत् प्रथमम् अक्षरम् आ प्लस् आ भवति उपाविशत् अस्तु वा यदा सन्धिः भवति वयं पार्थक्येन सन्धौ ये यानि अक्षराणि भवन्ति तानि न वदामः तत्र सन्धिः अभवत् विकारः अभवत् विकारः इत्युक्ते परिवर्तनम् अभवत् आ प्लस् आ एव वक्तव्यम् उपाविशत् अस्तु वा मल्लिकार्जुन पृच्छति अपृच्छत् कृष्णार्जुन क्रीणाति निद्राति निद्राति अस्ति वा अनिद्रत् पुरातन कोष्टकमस्ति अस्तु ओके निद्राति चिन्तामस्ति निद्राति अनिद्रत् अनिद्रत् अस्तु उत्तमं तत्र विद्या भगिनी ददाति अददात् अददात् एक प्रश्नः अस्ति महोदय किं निद्राति अनिद्रत् वा अनिद्रात् प्रायः तत्र एकक्षणम् अहं वदामि तत्र दीर्घं किमर्थं नास्ति भूतकाले तत्र वदामि एकक्षणं वदामि तत्र अग्रे कोऽपि वदतु तत्र कस्य क्रमः राकेशस्य किल आम् क्रीणाति क्रीणाति अक्रीणात् अक्रीणात् अस्तु अनन्तरं राधा भगिनी राधा भगिनी वा अथवा एषः वा अस्मि महोदय अस्मि अस्तु अस्तु वन् सेकेण्ड् किं पदं महोदय जानाति वा जानाति जानाति ओके जानाति अजानत् अजानत् अस्तु मल्लिकार्जुन भवतः क्रमः वा करोति अकरोत् अनन्तरं कृष्णार्जुन पुनः स्वीकरोति स्वी प्लस अकरोत् किं भवति ई प्लस स्व्यकरोत् इति भवति ई स्थाने यकारः स्व्यकरोत् स्वी प्लस स्व्यकरोत् इति भवति अस्तु वा अस्तु महोदय विद्या भगिनी शृणोति अशृणोत् शृणोति अशृणोत् राकेश गृह्णाति अगृह्णात् गृह्णाति अगृह्णात् अस्तु सम्यक् राधा भगिनी महोदय ओके रोदिति अरोदत् अरुदत् इति भवति प्रायः अरुदत् वा अरोदत् वदामि तद् अहमपि इदानीं न स्मरामि वदामि मल्लिकार्जुन महोदय अत्र माम् एकः शङ्कः अस्ति 20 प्लस् अधिका किं भवति तदनन्तरं वदामः इदानीं तु तद् भिन्नः वदामि तद् मल्लिकार्जुन शक्नोति अशक्नोत् शक्नोति अशक्नोत् कृष्णार्जुन पूजयति अपूजयत्
अपूजयत् विद्या भगिनी प्रेषयति अप्रेषयत् अप्रेषयत् राकेश प्रक्षालयति प्र उपसर्ग अस्ति वा प्रक्षालयति सत्यं क्षालयति प्रा प्राक्षालयत् प्र प्लस अक्षालयत् प्राक्षालयत् प्राक्षालयत् सम्यक् तत्र भवती वदति वा मां वा महोदय सत्यं सत्यं सत्यम् ओके स्थापयति अस्थापयत् अस्थापयत् सम्यक् मल्लिकार्जुन जी सूचयति असूचयत् सूचयति सूचयति असूचयत् अस्तु तर्जयति अतर्जयत् अतर्जयत् अनन्तरम् आह्वयति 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 आह्वयत् आह्वयत् आह्वयति आह्वयत् आह्वयत् आ इति अस्ति तत्र सो ओहयति इति तत्र क्रियापदम् आह्वयत् यथा आगच्छति तथा आगच्छत् आह्वयत् इति भवति अस्तु वा सो एवं तत्र किमर्थं वयम् इदानीम् एतत् सर्वं कृतवन्तः इत्युक्ते महोदय वयम् अवगच्छामः किं भगिनि तत् आह्वयत् भवति वा तत् आह्वयत् आह्वयत् ओके इत्युक्ते क्रिया उपसर्गसहितानि क्रियापदानि भवन्ति तथा सुलभतया वयं रूपाणि वक्तुं न शक्नुमः कष्टम् अनुभवामः तदेव तदर्थमेव तत्र किम् अस्ति एवं तत्र तन्निमित्तमेव तत्र गतवान् गतवती पठितवान् पठितवती इति तत्र रूपाणि भवन्ति इति अस्ति तत् अस्तु वा सो महोदय एक वन ऑब्जर्वेशन हाँ एतत् रूपेण उपयुज्यत्वा लिङ्गभेदः नास्ति पठति अपठत् अपठत् पुल्लिङ्गं स्त्रीलिङ्गं द्वयमपि सत्यं परन्तु तदपेक्षया एवम् इदानीं भवन्तः सर्वे उपसर्गसहितानि रूपाणि वक्तुं कष्टम् अनुभूतवन्तः सो तदपेक्षया गतवान् गतवन्ति गतवती सुलभं भवति सत्यं सत्यं सत्यम् अस्तु तर्हि वयम् अग्रे सरामः तत्र निद्राति विषये तत्र नीति उपसर्गः किल सो तेन किं भवति द्राति तत्र द्राति इति क्रियापदम् अद्रात् इति भवति सो नी इति अस्ति सो तत्र इकारस्य स्थाने यकारः भवति न्यद्रात् इति वक्तव्यं न्यद्रात् इति वक्तव्यम् अस्तु वा सो अनन्तरं राधा भगिनी भवत्याः प्रश्नः कः विंशतिः किम् 20 अधिक तत्र तु किं वदामः तत्र तु समस्तपदत्वेन भवति 20 इति वदामः 20 प्लस् अधिक इति वदामः तत्र तु 20 इति एकं पदं परन्तु अधिकः इति अन्यत् पदम् अस्ति इति चिन्तयामः तत्र उदाहरणं 20 अधिकाः जनाः सन्ति इति चिन्तयामः सो जनाः इति तत्र विशेषं भवति विशेषणत्वेन 20 अधिकाः इति वदामः इत्युक्ते 20 जनाः संख्या 20 अपेक्षया इतोपि अधिका अस्ति सो तदर्थमेव तत्र किं कुर्मः 20 अधिकतया इति कृत्वा
विंशत्यधिक तत्र तु समस्तपदं भवति विंशत्यधिकाः जनाः इति अवगतम् तत्र सन्धि किं सन्धि यण् सन्धिः यण् सन्धिः एव ओके सो इकारः विंशति इ अस्ति अनन्तरम् अधिक आ अस्ति अत्र विसर्ग अस्ति खलु तदर्थमेव भगिनी तदेव उक्तवान् इदानीं विसर्गः न भवति इति किमर्थं न भवति समस्तपदमस्ति समस्तपदं भवति चेत् विसर्गः गच्छति तत्र किमर्थमित्युक्ते समस्तपदे केवलं मूलशब्दः एव भवति इदानीं वयं तत्र किं वदामः तत्र हा इदानीम् एवं चिन्तयामः तत्र झटिति न स्फुरति भारतवासिनः इति चिन्तयामः भारतवासी इति तत्र तत्र तु किं भवति भारतम् इति पदं देशस्य नाम भारतं परन्तु यदा वयं भारतवासिनः इति वदामः तत्र तु भारतं वासिनः इति न वदामः भारत मूलशब्दः तदेव स्वीकुर्मः अनन्तरं वासी इति वासिन् इति तत्र मूलशब्दः वासिनः तत्र तु वासिन् नकारान्तः शब्दः तत्र तद् स्वीकुर्मः अनन्तरं यदा योजयामः भारतवासिन् इति भवति तस्य रूपाणि भारतवासी भारतवासिनः इति बहुवचने तथा यदा तथा वदामः तत्र तु भारतम् इति न भवति किल तथा विंशतिः इति तत्र रूपं तत्र प्रथमाविभक्तौ प्रथमाविभक्तौ एकवचने स्त्रीलिङ्गे परन्तु तस्य मूलरूपम् अस्ति विंशति इकारान्तः स्त्रीलिङ्गशब्दः वयं यदा समस्तपदं कुर्मः विंशतिः विंशति तत्र किं भवति विंशतेः अधिकाः इति तत्र पदद्वयं भवति यदि पदद्वयं योजयामः तत्र तु प्रथमं किं भवति विंशतेः इति तत्र समस्त समासविषयः इदानीं मास्तु भवती किमपि उक्त्वा माम् अन्यत्र नयति इदानीं तु भवती चिन्तयतु विंशत्यधिकाः जनाः इति तत् पर्याप्तं अनन्तरं पुनः एका शङ्का अस्ति महोदय भवान् गतवारम् उक्तवान् यावन् यावत् यावति इति अपि प्रयोजनं कुर्मः इति यावान् यावान् पुंलिङ्गशब्दे एव वा पुंलिङ्गे मध्ये उपयोगं करणीयं खलु सत्यं सत्यं यावान् जनाः सन्ति तावान् धनं तावान् चषकः नास्ति न तथा न भवति तत्र चषकाः न सन्ति न एकक्षणं प्रथमं तु तत्र यावान् इति न भवति जनाः इति किं वचनं पुंलिङ्गं जनाः बहुवचनं वचनं बहुवचनं बहुवचनं यावान् इति किं वचनं यावन्ति यावान् एकवचनमेव वा यावान् इति एकवचनं भवति यावन्तः यथा भवान् भवन्तः यावन्तः जनाः सन्ति तावन्तः चषकाः न सन्ति बहुवचने वक्तव्यं किमर्थं विशेषणं तद् यावान् इति विशेषणं भवति जनः इति विशेषं भवति तदर्थमेव यावन्तः जनाः इति वक्तव्यम् ओके अवगतं महोदय यावति उपयुज्य एकवाक्यं वदतु महोदय यावति इति स्त्रीलिङ्गे तदेव भवती वदतु इदानीं यावति इति स्त्रीलिङ्गे अस्ति वदतु ईकारान्त स्त्रीलिङ्गशब्दः यावती गोपी यावन्त्यः युवत्यः सन्ति तावन्त्यः
मापिकाः न सन्ति। अस्तु इदानीं नदी इति शब्दः बहुवचने किं भवति? नदी नद्यौ नद्यः, नदी नद्यौ नद्यः, नदी नद्यौ नद्यः। तावती यावती यावती यावत्यः, किमर्थं किमर्थं नकारं योजितवती? यावन्त्यः नास्ति, यावत्यः। यावत्यः एव हा उक्तवती महोदय। यावत्यः यावत्यः इति उक्तवती वा? अस्तु अस्तु तर्हि केवलं पुल्लिङ्गे एव यावन्तः इति भवति, स्त्रीलिङ्गे नकारः नास्ति। यावती यावत्यः, तावती तावत्यः। अस्तु अत्र यावत् तावत् नपुंसकलिङ्गे खलु, यावत् तावत् सत्यं। नपुंसकलिङ्गं, न सो तत्र नपुंसकलिङ्गे अपि एकवचनं बहुवचनं अस्ति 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 तत्रापि भवति, परन्तु इतोपि एकमस्ति। यावत् तावत् इति न केवलं तत्र नपुंसकलिङ्गे शब्दः अव्ययत्वेन अपि भवति। अव्ययं नाम त्रिषु लिङ्गेषु समानं, त्रिषु वचनेषु समानं तथापि भवति। यावत् तावत् इति तत्र अव्ययमपि अस्ति। अस्तु नपुंसकलिङ्गरूपं बहुलिङ्गं किं भवति? यावत् यावन्ति इति भवति। यावन्ति, यावत् धनमस्ति तावत् सद्बुद्धिः नास्ति। किं किं? यावत् धनमस्ति तावत् सद्बुद्धिः नास्ति। वक्तुं शक्नुमः, प्रायः न भवति। किमर्थं तत्र यावत् तावत् तत्र अव्ययत्वेन भवति, प्रायः भवति, परन्तु सद्बुद्धिः तत्र स्त्रीलिङ्गशब्दः। अनन्तरं यावत् तावत् इति भवति, तत्र तु सामान्यतया समानलिङ्गं भवतु इति अस्ति। तत् दोषः एव, तत् अहं विस्मृतवती महोदय। सो इत्युक्ते यावत् धनमस्ति तावत् किं वदामः, दानं न भवति, तावत् दानं न करोति, चिन्तनं न भवति, सच्चिन्तनं न भवति, सच्चिन्तनं न भवति, तथा किमपि वक्तुं शक्नुमः। पुंलिङ्ग बहुवचनरूपं यावन्ति भवति वा नपुंसकलिङ्गे? सत्यं, यावन्ति। यावन्ति इति तत्र दीर्घः नास्ति, ह्रस्वः भवति। अस्तु वा? अस्तु महोदय, धन्यवादः। तर्हि तदर्थमेव तत्र किमस्ति, वयं उपसर्गसहितानि क्रियापदानि यदा भवन्ति तेषां भूतकालरूपाणि वक्तुं कष्टमनुभवामः। तदर्थमेव तत्स्थाने गतवान्, पठितवान्, गतवती, पठितवती इति प्रयोगं कुर्मः। अनन्तरं यथा मल्लिकार्जुनमहोदय उक्तवान्, तत्र तु लिङ्गभेदः भवति। क्रियापदां तु लिङ्गभेदः नास्ति, अत्र तु लिङ्गभेदः नास्ति, परन्तु मल्लिकार्जुनमहोदय उक्तवान् तत्रैव करालहरि किं भवति, क्रियापदमस्ति चेत् पुरुषभेदः भवति। इत्युक्ते पठति, पठामि इति भिन्नं रूपं तत्। अत्र तु पुरुषभेदः नास्ति। कृष्णार्जुनः पठति अथवा पठितवान्, अहं पठितवान् इति तत्र केवलं पुरुषः भवति चेत् समानं रूपं भवति। मल्लिकार्जुनमहोदय अवगच्छति वा? अवगच्छति। सत्यं तत्र लिङ्गभेदः, परन्तु पुरुषभेदः अपि नास्ति तेन। आवगच्छत् तद् मल्लिकार्जुनः अवागच्छत्, अव इति उपसर्गः, अवागच्छत्। परन्तु यदा मल्लिकार्जुनः स्वयं वदति तदा किञ्चित् भिन्नं वक्तव्यम्। अहम् अवगच्छम्, अवागच्छम् इति वक्तव्यम्। अवागच्छम् इति वक्तव्यं। रूपं किं? रूपं भिन्नम्। अस्तु, तर्हि वयम् अग्रे सरामः। तत्र कृष्णार्जुन भवान् पठति वा? गतवान्, पठितवान्। अस्तु महोदय। गतवान्, पठितवान् इत्यादीनि भूतकृदन्तरूपाणि तवतु प्रत्ययान्तानि इति उच्यन्ते।
एतानि क्रियापदानि न एतेषां विभक्तिरूपाणि गतवान् गतवन्तौ गतवन्तः इत्येवं भवन्ति। क्रियापदानां तु पुरुषव्यवस्था भवति। गच्छति गच्छामि इत्येवम्। एतानि क्रियापदानि न चेदपि क्रियापदस्य अर्थम् एव सूचयन्ति। अतः एव क्रियापदस्थले एतेषां प्रयोगः क्रियते। तदेव अहमपि उक्तवान्। एतानि गतवान् पठितवान् इति तत्र क्रियापदानि न सन्ति, परन्तु क्रियापदस्य अर्थं ददाति। भूतकालार्थे तेषां रूपाणां प्रयोगं वयं कुर्मः इति। अस्तु वा? तर्हि अभ्याससङ्ख्या 31। 31 तत्र तु केवलं कृत उक्त इति किमपि अस्ति। तदनुगुणं वान् अथवा वती इति योजयन्तु इति। उदाहरणं विद्याभगिनी प्रथमं किं? सेवकः कार्यं कृतवान्। मल्लिकार्जुन माता पुत्रीं आहूतवती। तथा। अस्तु वा? सो वान् वति इति यथा योग्यं तत्र योजयामः इति। तद् 31तमे अभ्यासे अस्ति। 32 तमे अभ्यासे किम् अस्ति? तत्र भूषणः इति कश्चित्, सः भिन्नानि कार्याणि कानि कारणीयानि इति लिखति एकत्र। अनन्तरं रात्रे किं कृतं किं न कृतम् इति सः तत्रैव आवल्यामेव लिखति। यदि तेन कृतं तर्हि टिक् मार्क्, न कृतं एक्स् मार्क्, तथा। सो तर्हि किं कृतवान् किं न कृतवान् इति तत्र लिखन्तु इति। उदाहरणं भूषणः अध्यापकस्य गृहं न गतवान्। गच्छामि इति अस्ति, अत्र तु भूतकालरूपं गतवान् इति। तथैव द्वितीयं वाक्यं भूषणः मित्रेण सह चर्चां किं कृतवान् इति। अस्तु वा? तत्र पञ्चमं पश्यामः। भूषणः युतकवस्त्रं न क्रीतवान् इति। अस्तु वा? तथा लिखन्तु। अनन्तरं 33तमः अभ्यासः 33। तत्र प्राणेशः इति अपरः जनः, सः तु अध्यापकः कुत्रचित्। अनन्तरं वार्षिकोत्सवनिमित्तं भिन्नान् विद्यार्थीन् सः योजयति भिन्नेषु कार्येषु। काश्चन विद्यार्थिन्यः तत्र कृतवत्यः, काश्चन न कृतवत्यः कार्याणि। तत्र उदाहरणं विद्याभगिनी तृतीयं माला अतिथिगृहं न गतवती। मल्लिकार्जुन कावेरी षष्ठं कावेरी रङ्गवल्लीचूर्णं न आनयत्। आनीतवती महोदय। आनीतवती। रैट्। आनयत् इत्यादिकं केवलं अस्माकम् अभ्यासार्थं तावदेव। अधुना तु आनीतवती। गतवान् पठितवान् इत्येव। अस्तु वा? रैट्। कावेरी रङ्गवल्लीचूर्णं न आनीतवती। अनन्तरं 34 अभ्यासः तमः अभ्यासः। तत्र आवरणे किमपि अस्ति, तदनुगुणं तत्र भूतकृदन्तरूपं तत्र योजयामः इति। उदाहरणं कृष्णार्जुन छात्राः कोलाहलं कृतवन्तः। विद्याभगिनी बालिकाः
ते वाक्यानि उक्तवत्यः नो तृतीयं उक्तवन्तः अस्तु उक्तवन्तः अस्तु राधा भगिनी भवत्यः चतुर्थम् अभ्याससङ्ख्या चतुस्त्रिंशत् कथां लिखितवन्तः पुनः भवत्यः कथां लिखितवत्यौ पुनः वदतु भगिनी पुनः वदतु भवत्यः कथां लिखितवत्यः लिखितवत्यः बहुवचने मल्लिकार्जुन तत्र अन्तिमम् एताः उच्चैः हसितवन्तः महोदय एताः हसितवत्यः हसितवत्यः तत्र परीक्षायां समयः न भवति विचिन्त्य लेखनीयम् अथवा विचिन्त्य वक्तव्यं भवति अस्तु वा अस्तु तर्हि वयम् अग्रिमसप्ताहे तत्र अष्टमं पाठं पठामः समयस्य विषये तत्र भवति तद् वयं जानीमः एव शीघ्रं समापयामः अस्तु वा तर्हि इतोपि किञ्चित् मन्दमेव वयं पठन्तः स्मः परन्तु शीघ्रमेव सर्वं समापयामः कृपया भवन्तः तत्र सप्तमपाठपर्यन्तं ये अभ्यासाः सन्ति तान् अभ्यासान् समापयन्तु अस्तु वा इत्युक्ते हस्तेन यत्र यत्र लेखनीयमस्ति लिखन्तु अनन्तरं पठन्तु अनन्तरं वदन्तु अपि तत्र कार्यत्रयमपि अपेक्षितं सम्भाषणं पठनं लेखनम् अस्तु अस्तु मङ्गलश्लोकम् उक्त्वा समापयामः तत्र अग्रिमगुरुवासरे मिलामः अहं यथा उक्तवान् तत्र जून् मासस्य 17तः आरभ्य अहम् अत्र न भवामि इत्युक्ते तत्र जून् 18 प्रायः न जानामि जून् 18 न क्षम्यतां वयं तु गुरुवासरे मिलामः किल सो गुरुवासरे इत्युक्ते जून् 20th तत्र जून् 20th जून् 27th प्रायः वर्गस्य विषये न जानामि तत्र परन्तु भवन्तः किं कुर्वन्तु भवन्तः आगच्छन्तु किमर्थं तत्र जूम् तु ओपन् भवति तत्र तस्मिन् समये दिस् जूम् just because I log in doesn't mean it gets activated. It is activated all the time. इत्युक्ते भवन्तः वर्गम् आगच्छन्तु 6 वादने अभ्यासं कुर्वन्तु अस्तु वा सो अभ्यासमपि किं कुर्वन्तु इत्युक्ते उदाहरणं जून् किम् उक्तवान् अहं 13 वर्गः भवति अस्माकं 13th we will meet अहं भवामि 20th 27th अहं न भवामि तदा भवन्तः किं कुर्वन्तु आगच्छन्तु 13th जून् 13th दिने यत् पठितवन्तः तद् अनुवर्तयन्तु if you had completed one lesson go to the next lesson तत्र पठन्तु प्रश्नाः सन्ति चेत् put it in WhatsApp ओ गोविन्द वयम् एतत् पठितवन्तः अत्र संशयः अस्ति उत्तर समाधानं किम् इति अस्तु वा अहं समाधानं ददामि केवलं रेकार्डिंग् न भवति वर्गस्य परन्तु चिन्ता नास्ति तत्र सो भवन्तः अग्रे पठन्तु अस्तु महोदय आगामि मंगलवासरे अहं भारतं गमिष्यामि महोदय अस्तु for चिन्ता नास्ति 6 weeks अस्तु अस्तु परन्तु I'll try to log in from there also but yeah मम अपि सः एव समस्या बाली इंडोनेशिया तत्र गन्तव्यं तत्र कालेज् छात्राणाम् एवमस्ति भवतां गृहे अपि कालेज् छात्राः सन्ति if you have college students or post college working professionals but under 30 संस्कृतम् इच्छन्ति बाली शिबिरं प्रति प्रेषयितुं शक्नुवन्ति भवन्तः अस्तु मिलामः सर्वे भवन्तु सुखिनः
सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। तर्हि वयं पुनः मिलामः। शुभरात्रि। पुनः मिलामः। शुभरात्रि। धन्यवाद। धन्यवाद। शुभरात्रि।